हरे कृष्णा, वेलकम टू आवर चैनल ड्रॉपलेट्स ऑफ नेक्टर। टुडे वी विल बी रिसाइटिंग 11th चैप्टर ऑफ भगवद गीता। अर्जुन उवाच मद अनुग्रहाय परमं गुह्यम अध्यात्म संगितं यत्वोक्तं वचस्तेन मोहो अयम विगतो मम भवापयेयो हि भूतानां श्रुतो विस्तरसो मया त्वतः कमल प्रत्राक्ष महात्मयम् अपि च व्ययम् एवमेताद् यथा त्वाम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तम मन्यसे यदि त्वच्छक्यं मया द्रष्टुम् इति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मन अव्ययम्। श्री भगवान उवाच पश्य मे पार्थ रूपाणि शतशोऽथ सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यन्वसून् रुद्रान् अश्विनौ मारुतस्तथा बहूनि अदृष्टपूर्वाणि पश्यश्चार्याणि भारत इहैकस्थं जगत्कृष्णं पश्याद्य च सचराचरं मम देहे गुणाकेश यच्चान्या द्रष्टुम् इच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषः दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वर्यं। संजय उवाच एवमुक्त्वा ततो राजन् महान् योगेश्वरो हरि दर्शयम् अश पार्थय परमं रूपम् ऐश्वर्यम् अनेकवक्त्रं नयनम् अनेकाद्भुतः दर्शनम् अनेकदिव्यभारणं दिव्येन कोदयतम् अद्युतं दिव्यमाल्यम्बरं धरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं अनंतं विश्वतो मुखं दिवि सूर्य सहस्रस्य भवेद् युगापद उत्थितः यदि बाहा सदृशी सा भासस्तस्य महात्मनः तत्रैकस्थं जगत्कृष्णं प्रविभक्तमने कथा अपश्याद देवदेवस्य शरीरी मे पांडवस्तदा ततः स विस्मयाविष्टो हृष्टा रोमधनञ्जयः प्रणम्य शीर्षा देवं कृताञ्जलिरभाषत। अर्जुन उवाच पश्यामि देवांस्तव देवदेवहे देहे सर्वांस्तथा भूतविशेषसङ्घान् ब्रह्मणम् ईशं कमलासनस्थम् ऋषींश्च सर्वान् उरगांश्च दिव्यान् अनेकबाहुदरवक्त्रनेत्रं पश्यामि त्वां सर्वतो अनन्तरूपं नान्तं न मध्यं न पुनस्त्वतवादिं पश्यामि विश्ववरविश्वरूप कीर्तिनां गादिनां चक्रिणां च तेजो राशिं सर्वतो दीप्तिमान्तम् पश्यामि त्वां दुर्मिक्षयं समन्ताद् दीप्तिनालार्कद्युतिम् अपरमेयं त्वामक्षरं परमं विधि त्वं त्वामस्य विश्वस्य परं निधि निदानां त्वाम् अव्यय शाश्वत धर्म गुप्ता सनातनस्त्वां पुरुषो मतौ मे अनादि मध्यन्तम् अनंत वीर्यम् अनंत बाहुं शशि सूर्यनेत्रं पश्यामि त्वां दीप्तहूतस वक्त्रं स्वतेजसः विश्वम् इदं तपन्तम् द्वौ आ पृथ्वी वयोरिदं आंतरं हि व्याप्तं तवैकेन दिशश्च सर्वः दृष्ट्वाद्भुतं रूपं उग्रं तावेदं लोकत्रयं प्रवेथितं महात्मान् अमिहि त्वां सुरसंघ विशन्ति केचित् भीतः प्राञ्जलयो गृणन्ति स्वस्तिति उक्त्वा महर्षि सिद्धा संघः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्य वसवो ये च साध्य
विश्वे अश्विनो मरुतश्चोष्मापश्च गंधर्व यक्षासुर सिद्ध संघ वीक्षन्ते त्वां विस्मितश्चैव सर्वे रूपं महते बहुवक्त्रनेत्रं महाबाहो बहु बहुरूपदं बहुदरं बहुद्रंस्त्रिष्करलं दृष्ट्वा लोकः प्रव्याथितस्तथाहं नाभास्पृशं दीप्तम् अनेकवर्णं व्यतानां दीप्तवसल विशालनेत्रं दृष्ट्वा हि त्वां प्रव्याथितेन्द्रतात्मा धृतिं न विन्दामि समं च विष्णो दंष्ट्रकरलाणि च ते मुखानि दृष्ट्वैव कालनाल सन्निभानि दिशो न जनेन लेभे च शर्म प्रसीद देवेश जगन्निवास अमी च त्वां धात्राष्ट्रस्य पुत्रः सर्वे सहैव वाणी पालसङ्घे भीष्मो द्रोणः सुतापुत्रस्तथासो सहस्मादीयैरपि योद्धामुखे वक्त्राणि ते त्वरामाना विशन्ति दंष्ट्रकरलाणि भयानकानि केचित् विलग्नदशानन्त्रेषु संदृशन्ते चुनिते उत्तमानघै यथा नदीनां बहवो अम्बुवेगः समुद्रमेवमेवाभिमुखद्रवन्ति तथा तवामि नरलोकवीरा विशन्ति वक्त्राणि अभि विज्ज्वलन्ति यथा प्रदीप्तां ज्वलनं पतङ्ग विशन्ति नाशे समृद्धा वेगः तथैव नाशाय विशन्ति लोकास्तवापि वक्त्राणि समृद्धवेगः लेलिह्यासे ग्रंशानां समन्तल् लोकान् समग्रान् वदनैर्ज्वलाभिः तेजोभिरपूर्य जगत् समग्रं भाषस्तवोग्रह प्रतन्ति विष्णु अख्याहि मे को भवान् उग्ररूपो नमोस्तु ते देववार प्रसीदा विज्ञातुमिच्छामि भवन्तम् आद्यं नाहि प्रजनानि तव प्रवृत्तिं श्रीभगवान् उवाच कालोऽस्मि लोकशयकृतप्रवृद्धो लोकान् समाहृतम् इह प्रवृत्तः ऋते अपि त्वां न भविष्यन्ति सर्वे ये अवस्थितः प्रत्यानिकिषे योद्धा तस्मात् त्वाम् उत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्वैराज्यं समृद्धं मया वेते निहितः पूर्वमेव निमित्तमात्रं भव्यसव्यसाची द्रोणं च भीष्मं च जयद्रथं च कर्ण तथान्यान्पि योद्धवीरान् मया हतांसि त्वां जाहि मां व्यवस्थितः युद्धस्व जितासि रणे सप्तनान् सञ्जयवाच एतत् श्रुत्वा वचनं केशवस्य गीताञ्जलिविपमानः कृते नमस्कृत्वा भूया एवः कृष्णं स गद्गदां भीतभीत प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकृतया जगत्प्रहस्यते अनुराज्यते च रक्षांषि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्घः कस्माच्च ते च तेन नामेरान् महात्मान् गरीयासि ब्राह्मणोऽपि अधिकर्त्रे अनन्तदेवेश जगान्निवेश निवास त्वाम् अक्षरात् सत् असत् तत्परं यत् त्वाम् यदि देवः पुरुषः पुराणास् त्वाम् अश्च विश्वस्य परं निधाना वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वम् अनन्तरूपम् वायुर्यमग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वां प्रपितामहश्च
नमो नमस्ते अस्तु सहस्रकृत्वः पुनश्च भूयो अपि नमो नमस्ते। नमः पुरुषाद अथ पृथस्तस्ते नमो नम अस्तु ते सर्वता एव सर्व अनंतवीर्यमित विक्रमांस्त्वां सर्वं समापश्नुषि ततो असि सर्वः। सखेति मत्वा प्रसभं यद् उक्त्वं हे कृष्ण हे यादव हे सखेति अजानत महिमानं तवेदां मया प्रमदात् प्रणयानप्वापि यच् चवास्त्रतम् असात्कतोऽसि विहारसव्यसानि भोजनेषु एको अथ वापि अच्युत तत्समक्षम् तत्श्यामये त्वाम् अहम् अपरिमेयम्। पितासि लोकस्य चराचरस्य त्वाम् अस्य पूज्यश्च गुरुर्गरीयान् न त्वादसमो अस्ति अध्याधिकः कुतो अन्यो लोकत्रये अपि अपरतिमा प्रभव। तस्मात् प्रणाम्य प्रणिधाय कायं प्रसादये त्वाम् अहम् इषम् इद्यम्। पितेव पुत्रस्य सखेव सख्युः प्रियः प्रियार्थर्षि देव सोढुम्। अदृष्टपूर्वं हृषितो अस्मि दृष्ट्वा भयेन च प्रवेहिततं मनो मे। तदेव मे दार्शय देवरूपं प्रसीद देवेश जगन्निवास। किरीटीनां गादीनां चक्रहस्तम् इच्छामि त्वां द्रष्टुम् अहं तथैव। तेनैव रूपेण चतुर्भुजेन सहस्रबाहु भव विश्वमूर्ते। श्रीभगवान् उवाच मया प्रसन्नेन तव अर्जुनेदं रूपं परं दर्शितम् आत्मयोगात् तेजोमयं विश्व अनन्तम् अद्यं तन् यन्मे त्वाद् अन्येन न दृष्टपूर्वम्। न वेदयाज्ञाधिनैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रहे एवं रूप साख्य अहं नृलोके द्रष्टुं त्वाद् अन्येन कुरु प्रवीरः। माते वथा मा च विमूढभावो दृष्ट्वा रूपं घोरमिदृढं संयमेदम्। व्यपेत भी प्रितमनः पुनस्त्वं तदेव मे रूपमिदं प्रपश्यः। संजय उवाच इति अर्जुनं वासुदेवस्तथोक्त्वा स्वकं रूपं दर्शयन् एष भूयः। आश्वासनायमास च भीतमेनं भूत्वा पुनः सौम्यपहरात्मा। अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मिं संवृतः सचेतः प्रकृतिं गति। श्रीभगवान् उवाच सुदुर्दशम् इदं रूपं दृष्टवान् अशीयन् मां देवापि अस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। नाहं वैदैर्न तपसा न दानेन च यज्ञ शक्य एवं विधो द्राष्टुं दृष्टवान् असि मां यथा। भक्त्या त्वाननन्यासक्यो अहम् एव विधो अर्जुन ज्ञातुं दृष्टुं च तत्त्वेन प्रवेष्टुं च परन्तपः। मत्कर्मो कृण्मत्कर्म मत्परमो मद्भक्तः सङ्गवर्जितः नैर्वैरसर्वभूतेषु यस मामिति पाण्डवः। इति एकादश अध्याये समाप्तः। हरे कृष्ण।